ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अच्सन्धिप्रकरणे स्मः। अस्य प्रकरणस्य तत्र षोडशः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे वयं यद्यत् पठितवन्तः तदेकवारं स्मरामः। षोडशे पाठे अस्माभिः सर्वादौ झलां झषि इति सूत्रं पठितं। तत्र झलवर्णस्य झष इति आदेशः भवति कदा, यदा झष् प्रत्याहारस्थः कश्चन वर्णः परतः भवति तदा इति झष्ट्वं विहितं। नाम सुध ध य इत्यत्र पूर्वधकारस्य तत्र दकारः नाम झष्ट्वेन स्थानसाम्याच्च दकारविधानम् अस्माभिः ज्ञातं पठितं। समीचीनं। तदनन्तरं तत्र संयोगान्तस्य लोपः इति लोपः प्राप्तः भवति इति तदर्थं संयोगान्तस्य लोपः इति सूत्रं वक्ष्यते इति कृत्वा आदौ लोपः नाम कः इति स्पष्टतया अस्माकं कृते बोधितम्। अदर्शनं लोपः। तत्रापि प्रसक्तस्य अदर्शनम् एव लोपसंज्ञं स्यात् इत्येव सिद्धान्तः भवति। नाम विद्यमानस्य एव तत्र अदर्शनं लोपसंज्ञं स्यात्। यस्य तु कदापि विद्यमानता एव न जाता तस्य अदर्शनं लोपसंज्ञं न भवति। यदि अविद्यमानस्यापि लोपसंज्ञं कथयेम तर्हि दधि इत्यत्र यः न विहितः, दधि इत्यस्मात् यः न विहितः क्विप् तस्यापि लोपसंज्ञायां पुनः प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन तस्य उपस्थित्या ह्रस्वस्य पिति कृति तुक् इत्यनेन तुगागमः स्यात्। अनिष्टः प्रयोगः दधित् इति स्यात्। तन्मा भूत् एतदर्थं तत्र प्रसक्तस्य एव नाम विद्यमानस्य एव अदर्शनं लोपसंज्ञं भवति इति अस्माभिः वक्तव्यम् इति तत्र गतसूत्रे गतपाठे अस्माभिः पठितम्। तदनन्तरं गतपाठे एव संयोगान्तस्य लोपः नाम लोपपदार्थः नाम कः इति विज्ञाय संयोगान्तस्य लोपः इत्यस्य सूत्रस्यापि अस्माभिः आरम्भः कृतः। तत्र संयोगान्तस्य लोपः इत्यनेन उक्तं यत् संयोगान्तं यत् पदं तदन्तस्य लोपः स्यात्। एवञ्च अस्माकं सविधे सु द ध य इति एकं पदम् अस्ति। कुतः? यतः पूर्वपदं सुधीयत् तत्र समासे अस्ति तस्य एव तत्र सन्धिकार्यादिकं विधाय अत्र य इति लब्धः वर्तते। नाम एषा स्थितिः लब्धा वर्तते। अत्र च पदस्य अन्ते संयोगः वर्तते इति कृत्वा तत्र लोपः प्राप्तः वर्तते। नाम यकारस्य लोपः प्राप्तः वर्तते। परन्तु तत्रैव अस्मिन् सूत्रे अन्तग्रहणस्य सार्थक्यं वा अथवा स्पष्टतार्थमेव वा तद् उच्यते अथवा अनर्थकता वा अस्ति इति विचारः क्रियमाणः वर्तते। तत्र व्याख्यात्रा तूक्तं यद् अत्र संयोगान्तस्य लोपः इत्यस्मिन् सूत्रे अन्तग्रहणं स्पष्टतार्थमेव अस्ति। कुतः? यतः पदस्य इति अनुवर्तते विशेष्यरूपेण, अतः विशेषणं संयोगरूपम् अत्रैव वर्तते। अतः विशेषणं तदन्तस्य संज्ञा स्यात् स्वस्य च रूपस्य इति येन विधिः तदन्तस्य इत्यनेन सूत्रेण एव अत्र अपेक्षितार्थस्य प्राप्तिः भवति खलु। अतः किमर्थं तत्र अन्तग्रहणं कर्तव्यम् इति चेत् अन्तग्रहणं स्पष्टतार्थमित्युक्तं। परन्तु तत्र विद्वत्सु एव केषाञ्चित् तत्र इत्थम् अभिमतं वर्तते यत् अत्र संयोगान्तौ यस्य इति विग्रहलाभार्थम् अन्तग्रहणं कर्तव्यम्। एतादृशः विग्रहः कुतः अपेक्षितः?
नाम यत्र पदस्य अन्ते संयोगवर्णः नास्ति परन्तु अन्यस्य पदस्य योजनेन यत्र संयोगः लब्धः भवति सुदृशत्प्रासादः इत्यादिषु तत्रापि तत्र अन्त्यस्य तकारस्य लोपः यथा न स्यात् कुतः यतः सुदृशत् इत्यस्मिन् पदे तु तत्र संयोगवर्णौ न स्तः इति कृत्वा तत्र तकारस्य लोपः यथा न स्यात् तदर्थं तत्र किमिति उच्यते चेत् अन्तग्रहणं कर्तव्यम् अन्तग्रहणद्वारा संयोगान्तौ यस्य इति विग्रहः विवक्षितः अस्ति सूत्रकारस्य अतः अन्तग्रहणं कृतम् इति एके विद्वांसः कथयन्ति नाम केचन विद्वांसः एवं कथयन्ति इत्यर्थः परन्तु तन्नाभिमतम् अतः एव यत्तु इति आरम्भः कृतः अस्ति पङ्क्तेः शास्त्रकाराणाम् एषा शैली भवति भाष्यादिषु अपि अथवा अन्यत्रापि यदा कस्यापि खण्डनं कर्तव्यं भवति तदा यत्तु नाम यत् तु एवम् उक्तं तन्न एवं रीत्या आरम्भं कुर्वन्ति नाम पूर्वपक्षस्य तत्र यत्तु इत्यनेन आरम्भं कुर्वन्ति अथवा ननु इत्यनेन कुर्वन्ति ननु तु जिज्ञासादिषु अपि भवति अथवा पूर्वपक्षस्य उपस्थापने अपि भवति यत्तु इत्यस्य प्रयोगस्तु निश्चयेन यत्र यत्तु इत्यनेन पङ्क्तेः आरम्भः क्रियते तर्हि चिन्तनीयम् अत्र इदानीम् उच्यमानस्य विषयस्य अग्रे तन्न इत्यनेन खण्डनं करिष्यते इत्यर्थः तदेव उक्तवान् किं यत्तु संयोगौ अन्तौ यस्य इति विग्रहलाभार्थम् अन्तग्रहणम् अन्यथा सुदृशत्प्रासाद इत्यत्र पकारात् पूर्वतकारस्य लोपः स्यात् इति उक्तं प्रौढमनोरमायां भट्टोजिदीक्षितेन तन्न नाम तथा न अत्र अन्तग्रहणं स्पष्टतार्थमेव कुतः तदग्रे कथयति संयोगसंज्ञायाः व्यासज्यवृत्तित्वात् नाम संयोगसंज्ञा व्यासज्यवृत्तित्वम् अत्र लभते इदानीं व्यासज्यवृत्तिर्नाम का तदर्थं तु अस्माभिः यत्र एषः विचारः कृतः सः ग्रन्थः एव द्रष्टव्यः कथयति व्यासज्यवृत्तित्वात् प्रत्येकवृत्तित्वम् अभ्युपगम्य नाम प्रत्येकवृत्तित्वं तत्र संयोगसंज्ञायाः अभ्युपगम्य अन्तग्रहणप्रयोजनवर्णस्य व्यर्थत्वात् इति शब्दरत्ने विस्तरः नाम अन्तग्रहणप्रयोजनवर्णनस्य नाम अन्तग्रहणस्य यत् प्रयोजनं तस्य च वर्णनम् इत्थं यद् कृतं वर्तते किं संयोगान्तौ यस्य इत्यादि तस्य वैयर्थ्यम् एव वर्तते कुतः तत्र कारणमिदमेव दर्शितं वर्तते यच्च अत्र उक्तं किं संयोगसंज्ञायाः व्यासज्यवृत्तित्वात् प्रत्येकवृत्तित्वम् अभ्युपगम्य नाम प्रत्येकवृत्तित्वम् अभ्युपगम्य संयोगसंज्ञायाः व्यासज्यवृत्तित्वं भवति इति अस्य आशयत्वेन अहम् अर्थं कथयामि विस्तरस्तु तदेव किमुक्तम् इति शब्दरत्ने विस्तरः नाम प्रौढमनोरमायाः अपि व्याख्यानग्रन्थः यः वर्तते हरिदीक्षितः कश्चन विद्वान् समभूत् तेन हरिदीक्षितविदुषा प्रौढमनोरमायाः यद् व्याख्यानम् उक्तं वर्तते तत्र प्रौढमनोरमायाः अयं विचारः खण्डितः वर्तते इत्यर्थः एवं खलु नाम किमुक्तं संयोगसंज्ञायाः व्यासज्यवृत्तित्वात् प्रत्येकवृत्तित्वम् अभ्युपगम्य नाम प्रत्येकवृत्तित्वम् अभ्युपगम्य व्यासज्यवृत्तित्वं संयोगसंज्ञायाः भवति इत्यर्थः नाम संयोगसंज्ञा एषा या वर्तते सा संयोगसंज्ञा यत्र पदस्य अन्ते तस्य एव पदस्य अन्ते यत्र संयोगवर्णद्वयं न लभ्यते यतः पदस्य खलु संज्ञा उक्ता अतः तस्य पदस्य अन्ते अस्याः प्रवृत्तिः न भविष्यति यतः सुदृशत्प्रासादः इत्यत्र यत्र तु पदस्य अन्ते संयोग नाम तस्य एव पदस्य अङ्गभूतौ द्वौ वर्णौ यत्र लप्स्येते यथा सु द ध य उपास्य इत्यत्र तत्र ध य इति द्वौ लब्धौ वर्तेते तत्रैव संयोगसंज्ञा भवति इति एतादृशवृत्तित्वम् अथवा एतादृश प्रयोजनपरकत्वं संयोगसंज्ञायाः स्वतः एव भवति इति अभिप्रायः अत्र वर्तते अतः एतादृशव्याख्यानेनैव अत्र सुदृशत्प्रासादः इत्यादिषु संयोगसंज्ञा न सिद्ध्यति अतः वृथा तत्र संयोगान्तौ यस्य इत्यादिविग्रहः
इत्यादि विग्रहार्थं तत्र अन्तग्रहणं कृतम् इति न वक्तव्यम्। एतादृशं वर्णनं यद् प्रौढमनोरमायां कृतं तद् व्यर्थम् एव अस्ति इति शब्दरत्ने, नाम हरिदीक्षितेन रचिता काचित् व्याख्या शब्दरत्नम् इत्याख्या प्रौढमनोरमायाः, तत्र विस्तरेण एषः विचारः चर्चितः वर्तते। अतः अस्माभिः तत्रैव द्रष्टुं शक्यते इति। शब्दरत्नव्याख्यानं च प्रौढव्याख्यानेषु अन्तर्भवति। नाम सिद्धान्तकौमुद्याः व्याख्यानं प्रौढमनोरमायाः अपि प्रौढं व्याख्यानं शब्दरत्नव्याख्यानं भवति। ततः अन्यानि व्याख्यानि आरभ्यन्ते। लघुशब्देन्दुशेखरः, आदौ शब्देन्दुशेखरः, लघुशब्देन्दुशेखरः, तथा बृहच्छब्देन्दुशेखरः, एतावन्ति व्याख्यानानि सन्ति। इतोपि तत्त्वबोधिनी अधः अस्ति एव भवतां सविधे। अन्यानि अपि इतोपि बहूनि व्याख्यानानि सन्ति। भवतु। एवं तर्हि अत्र एवं रीत्या तत्र यदुक्तं वर्तते तन्न, नाम अन्तग्रहणस्य यत् प्रयोजनं प्रौढमनोरमायां दर्शितं तन्न भवति इत्यर्थः। एवं खलु। व्यासज्यवृत्ति इत्यस्य शब्दस्य च अर्थः इदानीं मया अत्र विवरणेन एव स्पष्टीकृतः। विस्तरेण अत्र शब्दगतः अर्थः कः वर्तते तत्तु तत्परिज्ञानाय तु अस्माभिः शब्दरत्नग्रन्थः एकवारं द्रष्टव्यः एव। भवतु। अपि च अत्र निरासः, खण्डनं यद् अन्तग्रहणस्य प्रयोजनाय, नाम अन्तग्रहणस्य प्रयोजनं यद् उक्तं वर्तते तस्य खण्डनार्थम् अत्र अस्माभिः सद्यः संक्षेपेणैव चिन्त्यते। यतः इदं खण्डनं न अत्रत्यः विषयः। इदं खण्डनं प्रौढग्रन्थस्थ एव विषयः, न च मूले चर्चितः इति कृत्वा अस्माभिः अत्र संक्षेपेणैव तस्य चर्चा कृता। अस्तु। परन्तु एतेन यदि कदाचित् सः उद्ग्रन्थः उद्घाट्य भवद्भिः द्रष्टव्यः स्यात् तर्हि कश्चन संस्कारः तु बुद्धौ भवत्येव। नाम तत्र कः विचारः, किमर्थम् एवं रीत्या उच्यते इत्यादि स्पष्टता तु तत्र नाम स्पष्टतां प्राप्तुं कश्चन प्राक्संस्कारः तु अस्माकं बुद्धौ भवत्येव इति। एवं किल। अस्तु। तर्हि एतावान् विषयः संयोगान्तस्य लोपः इति सूत्रस्थः भवति। तन्न इत्यतः च अस्माकं सप्तदशः पाठः अपि आरब्धः वर्तते। तन्न संयोगसंज्ञायाः व्यासज्यवृत्तित्वात् इत्यतः सप्तदशः पाठः अपि आरब्धः भवति। किञ्च अस्मिन् पाठे संयोगान्तस्य लोपः इति व्याख्यागतः विचारः अपि अस्माकं सम्पन्नः भवति। अग्रे इदानीं किं कथयति तत् पश्यामः। अग्रे उच्यते इति यलोपे प्राप्ते, मूले उक्तं खलु, इति यलोपे प्राप्ते। नाम सुधय, दकारोपि तत्र अस्ति एव खलु। सुदधय इति कथनीयम्। इति यकारस्य अनेन सूत्रेण लोपे प्राप्ते, एवं वा न वा? व्याख्यात्र सुधय इत्येव उच्यते। अस्माभिः तु पूर्वं तद् द्वित्वादिकं जष्ट्वादिकं सर्वं कृत्वा आगतं किल। अतः दकारः अपि अत्र योजनीयः। अस्तु। अनेन सूत्रेण यलोपे प्राप्ते तत् प्रतिषेधः आरभ्यते। नाम तस्य निषेधः इदानीम् अग्रे उच्यते। तदर्थं वार्तिकं यणः प्रतिषेधो वाच्यः इति। एवं किल। संयोगान्तस्य लोपः इत्यत्रैव पठितम् इदं वार्तिकं। वार्तिकानि च केन रचितानि वयं जानीमः। वार्तिकस्य च किं लक्षणम् इति ऋलुवर्णयोः मिथः सावर्ण्यं वाच्यम् इत्यत्र उक्तमेव। उक्तानुक्तदुरुक्तानाम् इत्यादि लक्षणपूर्वकम्। एवं किल। तर्हि यणः इति षष्ठीविभक्तेः एकवचनं भवति। प्रतिषेधः इति विधीयमानं प्रथमान्तं भवति। नाम अत्र विधानं कस्य? प्रतिषेधस्य विधानं खलु क्रियमाणं वर्तते। वाच्यः, प्रतिषेधः इत्यस्य विशेषणं भवति इदं। वाच्यः नाम वक्तव्यः इत्यर्थः। अतः तत्र सुदधय
इति यकारस्य अनेन सूत्रेण लोपे प्राप्ते एषा पङ्क्तिः पठिता एव अस्तु अग्रे अग्रे आगच्छन्तु यणः संयोगान्तप्रतिषेधो वक्तव्यः इत्यर्थः नाम यणप्रत्याहारस्थः कश्चन वर्णः संयोगान्तस्य लोपः इत्यनेन लोपं प्राप्नुवन् अस्ति यदि तर्हि सः न भवतु तस्य निषेधो वक्तव्यः इत्यर्थः एवं किल तदेव अत्र कथयति अनेन वार्तिकेन यकारस्य संयोगान्तलोपो न भवति इति शेषः नाम सु द ध य उपास्य इत्यत्र यकारस्य यः संयोगान्तलोपः प्राप्तः यतः पदस्य अन्ते अस्ति एषः यकारः पदस्य अन्ते कुतः वर्तते यतः सुप्तिङन्तं पदम् इत्यनेन सुधि इत्यस्य पदत्वम् अस्ति कुतः सुधीभिः उपास्य इति खलु विग्रहः कृतः आसीत् अतः तत्र कः सुप् भिस् सः लुप्तः परन्तु प्रत्ययलक्षणत्वेन तस्य पदत्वसम्पादनाय तु तस्य प्रत्ययलोपे प्रत्ययलक्षणं भिस् इति लुप्तः यदि तथापि सः तत्र तस्य पदत्वसम्पादनाय तस्य तद्गतलक्षणं तत्र उपस्थितमेव भवति अतः तस्य पदत्वम् अस्ति अतः पदस्य अन्ते अयं यवर्णः वर्तते इत्यर्थः एवं खलु अतः सः लोपः न भवति इत्यर्थः अग्रे कथयति इदं वार्तिकम् आकरे प्रत्याख्यातम् इति आकरे नाम तत्र महाभाष्यग्रन्थः अस्माकं व्याकरणवाङ्मये आकरग्रन्थेन उच्यते आकर इत्यस्य वस्तुतः अर्थः समुद्रः अस्माकं महाभाष्यमपि समुद्ररूपमेव तथा तत्र विद्यानाम् अपारः भण्डारः अथवा विद्यानाम् अपारा काचित् सम्पत् तत्र भवति अतः आकर इत्यपि उच्यते आकरे प्रत्याख्यातम् अत्र पादटिप्पणी काचित् उच्यमाना वर्तते एतद् मोतिलाल् बनारसीदास् इत्यतः प्रकाशितपुस्तके किं कथयति नाम प्रत्याख्यातम् इति पदे एव एकम् इति चिह्नं दत्वा पादटिप्पणी लिखिता वर्तते तत्र किं कथयति इह झलोझलि इत्यतः झल्ग्रहणम् अपकृष्य नाम झलोझलि इति सूत्रम् इत्यतः अग्रे भवति अतः झलग्रहणम् अपकृष्य एवं किल अग्रे भवति किल पश्यामः तत्र संयोगान्तस्य लोपः अष्टमाध्यायस्य द्वितीयपादस्य 23तमं सूत्रं भवति झलोझलि इति सूत्रं तु 26तमं सूत्रं भवति सत्यं यदा अग्रिमेभ्यः पदेभ्यः गतसूत्रं प्रति कस्यचित् पदस्य स्वीकारः क्रियते अथवा स्वीकारः शास्त्रे दृश्यते तर्हि तस्य कृते नाम उच्यते अपकर्षणम् इति किम् अपकर्षणं यदा गतसूत्रेभ्यः अग्रिमसूत्रं प्रति कस्यचित् सूत्रस्य आगमनं भवति क्षन्तव्यः कस्यचित् पदस्य आगमनं भवति यतः हलन्त्यम् इत्यत्र उपदेशे इत् इति च तदा तद् अनुवर्तनम् इत्युच्यते अनुवर्तनानुकर्षणयोः अयं भेदः अतः किं कथयति पादटिप्पण्यां किं कथयति इह झलोझलि इत्यतः झल्ग्रहणम् अपकृष्य संयोगान्तझलो लोपविधानात् इत्यादि पाठस्त्रुटितः इत्यनुमीयते नाम अत्र इति या पङ्क्तिः मूल्ये उक्ता खलु का इदं वार्तिकम् आकरे प्रत्याख्यातम् इति तत्र एतदनन्तरम् एषा पङ्क्तिः अस्ति सा पङ्क्तिः कदा नाम पुस्तकेषु उत्तरवर्तिपुस्तकेषु अथवा मातृकासु क्वचित् न दृश्यते इति इदमेव टेक्स्चुवल् क्रिटिसिसम् अथवा यद् आधुनिकभाषया उच्यते किल टेक्स्चुवल् क्रिटिसिसम् अर्थात् पाठसमालोचनं नाम एवमपि क्वचित् पाठः दृश्यते कथं पाठः नाम प्रत्याख्यातं कुतः प्रत्याख्यातं तत्र कारणमेकं वर्तते किं झलोझलि इत्यतः झल्ग्रहणम् अपकृष्य किं सूत्रं प्रति सूत्रे इदं यद् वार्तिकं पठितं
न किं सूत्रं वार्तिकं न सूत्रं प्रत्येव किं सूत्रं प्रति संयोगान्तस्य लोपः इति सूत्रं प्रति तत्र झलग्रहणम् अपकृष्य संयोगान्तझलो लोपः विधानात् नाम संयोगान्ते यः वर्तते झल् वर्णः तस्य एव लोपः इति विधानात् तर्हि झलोझलि इत्यतः झल् ग्रहणं यदि अपकृष्टं तर्हि तु अत्र अस्य वार्तिकस्य अपेक्षा एव नास्ति कस्य यणः प्रतिषेधो वाच्यः इति एवं किल यथा यणप्रत्याहारस्य आरम्भः कुतः भवति यवर ल खलु अस्य प्रतिषेधः उच्यते संयोगान्तलोपे कर्तव्ये परन्तु संयोगान्तझलः लोपः नाम संयोगान्ते विद्यते यः झल् वर्णः तस्य एव लोपः इति यदि अर्थः अत्र क्रियेत कुतः झलोझलि इति इत्यतः अग्रे विद्यमानात् सूत्रात् तत्र झलग्रहणस्य अपकर्षणं यदि कुर्मः तर्हि तु अस्य वार्तिकस्य अपेक्षा एव न भवति यदा संयोगान्तझलो लोपः नाम संयोगान्ते विद्यमानः यः झल् वर्णः तस्य लोपः भवतु इति यदि कथयामः तर्हि तु अस्य वार्तिकस्य अपेक्षा एव नास्ति कुतः यतः झल् वर्णः अन्ते न भवति क्व अत्र सुदधय य इति वर्णः झल् प्रत्याहारेणान्तर्भवति झमै इत्यतः झल् प्रत्याहारः आरब्धः वर्तते यणवर्णाः तु ततः पूर्वमेव समाप्ताः भवन्ति अतः एषः उपायः भाष्ये उक्तः वर्तते अतः कारणात् इदं वार्तिकं प्रत्याख्यातं भाष्यकारेण उक्तम् इदं वार्तिकं नापेक्षितम् इति वार्तिककारस्य अस्य वचनस्य खण्डनं भाष्यकारे कृतम् एतया युक्त्या अतः बालमनोरमा व्याख्याने इदं वार्तिकम् आकरे प्रत्याख्यातम् एतदनन्तरम् एतावती पङ्क्तिः योजनीया का इह झलोझलि इत्यतः झल् ग्रहणम् अपकृष्य संयोगान्तझलोलोपविधानात् इति परन्तु सा पङ्क्तिः क्वचित् बालमनोरमा व्याख्याने न दृश्यते अतः एषः सम्पादकः क्वचित् दृष्टवान् तां पङ्क्तिम् अतः तां पङ्क्तिम् अपि अत्र पादटिप्पण्याम् अस्माकं कृते बोधयन् अस्ति सम्पादकः एवं किल सम्पादकश्च अस्य कः वर्तते एकक्षणं सम्पादकः कश्चन तस्य नाम किम् महामहोपाध्याये गिरिधरशर्मा कश्चन वर्तते अपि च परमेश्वरानन्दशर्मणा च संशोध्य सम्पादिता एषा कौमुदी इति आरम्भे उक्तं वर्तते मोतिलाल् बनारसिदास् इत्यस्य प्रकाशने नाम इमाः पादटिप्पण्याः अपि सर्वत्र ग्रन्थेषु न लभ्येरन् कदाचित् गोपालदत्तपाण्डेवर्येण या सम्पादिता वर्तते बालमनोरमा अथवा अन्यैः विद्वद्भिः या सम्पादिता वर्तते बालमनोरमा तत्तु तेषां सविधे ये पाठाः यथा यथा आगताः तथा तैः तत्र स्पष्टतार्थं लिखितं भवति अतः अत्र एतां पङ्क्तिमपि भवन्तः अपि योजयन्तु यदि भवतां सविधे अन्यस्यां टीकायाम् एषा पङ्क्तिः अस्ति तर्हि तु विषयः स्पष्टः एव वर्तते तर्हि तु भ्रमाय न स्यात् यदि इदमेव प्रकाशनं भवतां सविधे अस्ति मोतिलाल् बनारसिदास् प्रकाशनं तर्हि तु तत्र पादटिप्पणी भवद्भिः एतावता दृष्टा एव स्यात् विषयश्च स्पष्टतां गतः एव स्यात् भवतु तर्हि एतदर्थं भाष्ये इदानीम् अथवा आकरे इदं वार्तिकं प्रत्याख्यातं वर्तते इत्यर्थः भवतु इदानीम् अग्रे किं कथयति तत् पश्यामः अस्तु तर्हि एतावता किं जातम् एतावता वयं संयोगान्तलोपात् रक्षिताः यतः संयोगान्तलोपः अत्र नेष्टः यतः संयोगान्तलोपः अत्र यदि स्यात् तर्हि तु सुध्युपास्यः इति रूपं नैव लप्स्यते किं रूपं लप्स्यते सुधुपास्यः यकारश्रवणमेव न स्यात् सुधुपास्यः इति तु अनिष्टः प्रयोगः सुध्युपास्यः इत्येव अपेक्षितः अतः अत्र संयोगान्तलोपस्य प्राप्तिः जाता प्राप्तिव्याजेनैव अस्माभिः लोपः अत्र अवगतः संयोगान्तलोपः इति सूत्रम् अवगतं संयोगान्तलोपः इति सूत्रस्य आशङ्काव्याजेनैव च अदर्शनलोपः इति सूत्रेण लोपः नाम कः इत्यपि अस्माभिः अत्र विषयः स्पष्टीकृतः एवं किल समीचीनम् अग्रे किं कथयति तत् पश्यामः अथात्र
यकारस्य अचः परत्वाभावात् अचपरकत्वाच्च एवं किल। किं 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 कथयति यकारः यकारः क्व वर्तते आदौ तु तत्र ग्राह्या स्थितिः सु द ध य उपास्यः इत्यत्र यकारः यः वर्तते सः किम् उच्यते यकारस्य अचः परत्वाभावात् नाम अचः परः नास्ति एषः यकारः कस्मात् परः वर्तते धकारात् परः वर्तते भावात् अचपरकत्वाच्च अपि च अस्मात् परतः कः वर्तते अच् वर्तते कः सः अच् उपास्यः इत्यस्य उकारः कस्य यकारस्य विषये उच्यमानं वर्तते एकः एव यकारः वर्तते सद्यः तु सुदधः य इत्यत्र एकः एव यकारः वर्तते एवं किल। अतः अचपरकत्वाच्च अनचि च इति द्वित्वा प्राप्तौ द्वित्वविधिमाः नाम अनचि च इत्यनेन अत्र द्वित्वं न प्राप्तं भवति परन्तु द्वित्वम् अपेक्षितं यकारस्यापि द्वित्वम् अपेक्षितं विकल्पेन अपेक्षितं यथा धकारस्य विकल्पेन द्वित्वम् अपेक्षितम् अतः अनचि च इत्यस्य तत्र प्रवृत्तिः जाता तद्वत् अत्र यकारस्यापि द्वित्वम् अपेक्षितम् एवं किल। यकारस्यापि द्वित्वम् अपेक्षितम् अतः परन्तु तद्वित्वम् अनिचि च इत्यनेन न प्राप्यते कुतः एकं तु एषः यकारः अचः परः नास्ति यथा धकारः अचः परः आसीत् सु इत्यत्र उकारात् परतः धकारः आसीत् तस्माच्च परः अच् नासीत् अतः तस्य द्वित्वं जातम्। अत्र तु उभयमपि नास्ति अचः परः अयं यकारः नास्ति अयं तु धकारात् परः वर्तते किञ्च अस्मात् परः अनच् अपि नास्ति अपि तु अच् अस्ति उपास्यः इत्यस्य उकारः वर्तते अतः अस्य तत्र द्वित्वं न भवति तदेव उक्तवान् द्वित्वा प्राप्तौ नाम द्वित्वस्य अप्राप्तौ अनचि च इत्यनेन अप्राप्तौ द्वित्वविधिमाः नाम अत्र द्वित्वविधिः उच्यते स च द्वित्वविधिः एवं भवति कथं भवति यणो मयो द्वे वाच्ये इति वार्तिकं भवति कथयति अनेन वार्तिकेन यकारस्य द्वित्वम् इत्यन्वयः इत्यर्थः नाम सुदधः य उपास्यः इत्यत्र यः यकारः तस्य अनेन वार्तिकेन द्वित्वं भवति इत्यर्थः एवं किल। तत्र अग्रे उच्यते ननु यदि नाम नाम यद्वार्तिकमुक्तं खलु यणोमयो द्वे वाच्ये तत्र समाना एव विभक्तिः वर्तते वा अथवा पृथक् पृथक् विभक्तिः वर्तते वा इति चिन्तनीयमस्ति नाम यणः इत्यत्र का विभक्तिः मयः इत्यत्र का विभक्तिः तत्र यद्यपि हसि च इत्यनेन उत्त्वविधानं कृत्वा यणो मयो इति श्रूयमाणं वर्तते यद्यपि वस्तुतः तत्र किं वर्तते यणः मयः यणः इत्यत्र यणः इति रूपं पञ्चम्यामपि भवति षष्ठ्यामपि भवति एवमेव मयः इति रूपं पञ्चम्यामपि भवति षष्ठ्यामपि भवति अतः अत्र नाम का विभक्तिः नाम कस्मिन् पदे का विभक्तिः वर्तते यणः इत्यत्र पञ्चमी वर्तते वा षष्ठी वर्तते वा मयः इत्यत्र पञ्चमी वर्तते वा षष्ठी वर्तते वा इति जिज्ञासायां तत्र मूले एव उक्तं पश्यन्तु अग्रे किं मयः इति पञ्चमी यणः इति षष्ठी इति पक्षे नाम अत्र मयः इति पञ्चमी अस्ति यणः इति पञ्चमी वर्तते क्षन्तव्यः मयः इति पञ्चमी वर्तते यणः इति षष्ठी वर्तते अथवा यणः इत्यत्र षष्ठी वर्तते मयः इत्यत्र पञ्चमी वर्तते इति पक्षे नाम एषः कश्चन पक्षः अपरः अपि पक्षः वर्तते यणः इत्यत्र पञ्चमी मयः इत्यत्र षष्ठी एवं वैपरीत्येन अपि वर्तते परन्तु सद्यः अत्र अस्माभिः किम् अवगन्तव्यं मयः इत्यत्र तु पञ्चमी अस्ति यणः इत्यत्र च षष्ठी अस्ति मयः इत्यत्र पञ्चमी यदि अस्ति तर्हि तत्र तस्मादित्युत्तरस्य इति परिभाषा उपतिष्ठते यणः इत्यत्र षष्ठी यदि अस्ति तर्हि तत्र षष्ठीसम्बन्धिन्यः परिभाषाः उपतिष्ठन्ते एवं किल। व्याख्यानम् अनुसरामः किं कथयति ननु यदि यणः इति पञ्चमी मयः इति षष्ठी एवं खलु
यदि अत्र यणः इत्यत्र पञ्चमी स्वीक्रियेत, मयः इति षष्ठी स्वीक्रियेत, तर्हि कथयति यणः परस्य मयः द्वित्वम् इति लभ्यते। एवं खलु? तर्हि यणः परस्य, यणः परः यः मयि वर्तते, नाम यणप्रत्याहारस्थात् वर्णात् परतः यः मयि प्रत्याहारस्थः वर्णः वर्तते, तस्य द्वित्वं स्यात् इति लभ्यते अर्थः। प्रकृते च नाम सूदाधः य उपास्यः इत्यत्र च यकारः न यणः परः। एवं खलु? यकारः यः वर्तते सः मयि यकारः न यणः परः, नाम यकारः यः वर्तते सः यकारः यणः परः नास्ति। एवं वा न वा? तत्र कस्मात् परः वर्तते अयं यकारः? धकारात् परतः वर्तते। धकारस्तु यणप्रत्याहारेण अन्तर्भवति। नापि मयि, नाम एषः यकारः मयि अपि नास्ति, मयि प्रत्याहारे यकारः नास्ति। मयि प्रत्याहारस्य तु आरम्भः ञमगणनम् इत्यस्य मकारात् भवति, ततः पूर्वमेव यकारः हयवरट् इत्यत्र पठितः भवति। तर्हि किं कर्तव्यं? तर्हि उच्यते अतः कथमनेन वार्तिकेन तस्य द्वित्वम् इत्यतः आह। नाम तर्हि तु अत्र यकारस्य, तस्य नाम कस्य? तस्य यकारस्य द्वित्वं न स्यात् तर्हि एतेन वार्तिकेन। कदा? यदि यणः इत्यत्र पञ्चमी, मयः इत्यत्र षष्ठी उच्येत तर्हि अत्र स्पष्टतार्थम् उच्यते किं मूले, किं मयः इति पञ्चमी, यणः इति षष्ठी, अथवा यणः इति षष्ठी, मयः इति पञ्चमी। विषयः तु एकः एव अस्ति। आम्, यदि विपरीतं क्रियते, यणः इति पञ्चमी इति उच्येत अथवा मयः इति षष्ठी यदि उच्येत, तर्हि तु यणः परः एषः यकारः न लभ्येत, न च अयं यकारः मयि अस्ति इत्यर्थः। एवं किल? अतः कथयति अतः कथमनेन वार्तिकेन तस्य द्वित्वम् इत्यतः आह। नाम स्पष्टतार्थम् उक्तं किं? नाम मयः अत्र पञ्चमी अस्ति भोः, यण इति च षष्ठी वर्तते। एवं खलु? अतः अर्थः कः लभ्यते? मयः परस्य यणः द्वित्वं स्यात् इति अर्थः लभ्यते। एवं न वा? तथा चेत् अत्र धकारः यः वर्तते सः मयि प्रत्याहारे अन्तर्भवति, ततः परतः यकारः अस्ति सः यणप्रत्याहारे अन्तर्भवति, अतः तस्य द्वित्वं भवति। निमित्तम् अथवा निषेधस्तु अत्र किमपि नोक्तं, नाम यत् अयं परतः अपेक्षितः इति नास्ति, अथवा तत्र अयं परतः नापेक्षितः इति अस्मिन् वार्तिके नास्ति। परतः व्यञ्जनं भवतु, स्वरः भवतु, यत्किमपि भवतु, वा न वा भवतु, तदापि एतेन वार्तिकेन द्वित्वं क्रियते इति। एवं खलु? मूले उक्तं किमुक्तं पश्यन्तु, अवधानेन तत्र पश्यन्तु। मय इति पञ्चमी, यण इति षष्ठी इति पक्षे, नाम अयं कश्चन पक्षः वर्तते, अपरः अपि पक्षः अत्र वर्तते। इति पक्षे यकारस्यापि द्वित्वं, नाम इति पक्षे, पक्षे नाम कोऽर्थः? नाम अस्माभिः सद्यः मयः इत्यत्र पञ्चमी स्वीकृता, यणः इत्यत्र षष्ठी स्वीकृता। तत्र एवमपि अस्य व्याख्यानं क्रियते। कथं? यणः इत्यत्र पञ्चमी, मयः इत्यत्र षष्ठी। तथा अस्य वार्तिकस्य व्याख्यानं कृत्वा अथवा विभक्तिनिर्देशं कृत्वा अन्यानि अपि उदाहरणानि साध्यन्ते। तानि उदाहरणानि यत्र आगमिष्यन्ति तत्र चर्चा भविष्यति, तत्र पुनः इदं वार्तिकम् उपस्थितं भविष्यति। यत्र वयम् अत्र यणः इत्यत्र पञ्चमीं मत्वा, मयः इत्यत्र षष्ठीं मत्वा, क्षन्तव्यः, यणः सत्यं, यणः नाम मयः इत्यत्र षष्ठीं मत्वा, यणः इत्यत्र पञ्चमीं च मत्वा, यत्र वयम् उदाहरणान्तरेषु द्वित्वं विधास्यामः। प्रकृते तु मयः इति पञ्चमी एव, यणः इति षष्ठी एव इति पक्षः एव अत्र आश्रितः वर्तते। नाम उभयथापि अस्य वार्तिकस्य व्याख्यानं भवति। अतः अत्र तदेव उक्तं मूले पश्यन्तु, व्याख्यायां पश्यन्तु, पक्षे इत्यनेन उभयथा व्याख्यानम् इष्टम् इति सूचितं। नाम इति पक्षे, मूले पक्षे इति पदग्रहणं यद् कृतं तद् पदग्रहणेन, नाम पक्षे इति वचनेन तत्र उभयथापि अस्य वार्तिकस्य व्याख्यानम् अस्ति। नाम यणः इति षष्ठी,
मयः इति पञ्चमी इति एकं व्याख्यानं भवति, यणः इति पञ्चमी, मयः इति षष्ठी इति अपरं व्याख्यानं वर्तते। अत्र तु वयं यणः इति षष्ठी, मयः इति पञ्चमी इति व्याख्यानमादाय तत्र यकारस्यापि द्वित्वं करिष्यामः एतेन वार्तिकेन। कथयति किमुक्तं? पक्षे इत्यनेन उभयथा व्याख्यानम् इष्टम् इति सूचितं। विनिगमनाविरहात् इति भावः, नाम अत्र एषा एव विभक्तिः स्वीकर्तव्या, अपरा विभक्तिः न स्वीकर्तव्या इत्यत्र यत्किमपि विनिगमकं नास्ति। विनिगमकं नाम अत्र किमपि मानं नास्ति, प्रमाणं नास्ति। यद् प्रत्युत पक्षद्वयं स्वीकृत्य तत्र तत्र अपेक्षितानाम् उदाहरणानां सिद्धिरेव तत्र अस्य उभयथा व्याख्याने लक्ष्याणि, नाम कृताः प्रयोगाः एव तत्र प्रमाणं भवन्ति। इदमित्थन्तया एव अत्र स्वीकर्तव्यम् इत्यत्र तु यत्किमपि विनिगमकं नास्ति इत्यर्थः। अपि च अपरः यः पक्षः सः तु अनुपदमेव अग्रे गत्वा स्पष्टीभविष्यति, यदा वयम् अस्यैव वार्तिकस्य तत्र अर्थं स्वीकरिष्यामः यत् यणः परस्य मयः द्वित्वं भवति। सद्यः तु अस्माभिः अत्र कः अर्थः स्वीक्रियमाणः वर्तते? मयः परस्य यणः द्वित्वं भवतु। अतः एव अत्र मयरूपात् धकारात् परतः यः वर्तते यण यकारः, तस्य द्वित्वम् अत्र विकल्पेन क्रियमाणं वर्तते। विकल्पेन एव इदमपि द्वित्वं भवति। एवं किल? यतः तदेव अनचिच इति विकल्पद्वित्वं वर्तते, अतः तस्मिन्नेव क्षेत्रे इदमपि द्वित्वम् इति कृत्वा इदं द्वित्वमपि विकल्पेन एव भवति इत्यर्थः। समीचीनं। कथयति तदेव तमेव विषयम् अग्रे कथयन् अस्ति, नाम विकल्पविषयं। किं कथयति? अत्रापि वार्तिके यरोनुनासिकेनुनासिको वा इत्यतः वा ग्रहणम् अनुवर्तते इति। नाम अत्रापि वा इत्यस्य अनुवर्तनेन अस्मिन् एतेन वार्तिकेन उच्यमानम् अपि कार्यं विकल्पेन भवति इत्यर्थः। समीचीनम्। अग्रे कथयति ततश्च फलितमाह तदिहेति मूले पश्यन्तु। तदिह धकारधकारयोः द्वित्वविकल्पात् चत्वारि रूपाणि इति। नाम अत्र धकारस्य धकारस्य द्वित्वं विकल्पेन भवति केन? अनचिच इत्यनेन। यकारस्य द्वित्वं विकल्पेन भवति केन? यणोमयो द्वे वाच्ये इत्यनेन। नाम एकस्मिन् पक्षे भवति, अपरस्मिन् पक्षे न भवति। एवञ्च विकल्पात् चत्वारि रूपाणि लभ्यन्ते, नाम सुध्युपास्यः इत्यत्र रूपचतुष्टयं लभ्यते इत्यर्थः। समीचीनं। तदेव अस्याः मूलपङ्क्तेः व्याख्यानं करोति व्याख्याता, तं पश्यन्तु। तदित्यव्ययं, नाम तद् इति अव्ययं वर्तते इत्यर्थः। कथयति एतासन्दर्भेण यत्प्रपञ्चितं, नाम एतावत्पर्यन्तं यत्प्रपञ्चितं यद्व्याख्यातं तेन इह कुतः? तदेव इको यणचि इत्यतः आरभ्य एतावत्पर्यन्तं येषु 17 पाठेषु अस्माभिः यद्यदेतावत् प्रपञ्चितं तेन इह नाम सूधय इत्यत्र यकारधकारयोः द्वित्वविकल्पात् चत्वारि रूपाणि सम्पद्यन्ते इत्यर्थः। नाम चत्वारि रूपाणि अत्र लभ्यन्ते इति। कथं चत्वारि रूपाणि लभ्यन्ते? तत्रुच्यते एकदधमेकयम् इति मूले उक्तं। मूले पश्यन्तु, एकदम् एकयं नाम प्रथमं रूपं तादृशं लभ्यते यत् एकदम् एकयं च भवति। कोऽर्थः? एकदम् इत्यस्य कोऽर्थः? तत् कथयति, विग्रहं दर्शयति व्याख्यायां। किं पश्यन्तु, एको धकारो यस्य तद् एकदम् इत्युच्यते। एवं किल? यस्य एकः एव धकारः तद् एकदं भवति इति। एवम् एकयम् इत्यपि नाम एकः यकारः यस्य यस्मिन् वा तद् एकयम् इति भवति। कथं? कथयति अग्रे। धकारयकारयोः उभयोः अपि द्वित्वाभावे, नाम धकारस्य द्वित्वाभावपक्षः अपि अस्ति खलु, केन? अनचिच इत्यनेन। एवं यकारस्यापि द्वित्वाभावपक्षः अस्ति खलु, नाम यस्मिन् पक्षे द्वित्वं न भवति, केन? यणोमयो द्वे वाच्ये। तत्र तु कथयति
एकदकारम् एकयकारं च प्रथमं रूपम् इत्यर्थः। अतः प्रथमं रूपम् एतादृशं लभ्यते इत्यर्थः। नाम यत्र एकः धकारः एक एव च यकारः भवति, सुधी उपास्यः सामान्यः तत्र साधारणः इरणं भवति, तावदेव सुध्युपास्यः इति रूपं सिद्धं भवति, प्रथमं रूपं सिद्धं। समीचीनम्। इदानीं द्वितीयं रूपं कथयति मूले किं द्विधं द्वियम् इति। नाम द्वितीयं रूपं कीदृशं लभ्यते, द्विधं द्वियं च भवति द्वितीयं रूपं। कथं द्विधम् इत्यस्य विग्रहः द्वौ धकारौ यस्य यस्मिन् वा तद्विधम्। एवञ्च द्वियं नाम द्वौ यकारौ यस्य तद्वियम् इति कथयति। किं कथयति पश्यन्तु। धकारयकारयोः उभयोः अपि द्वित्वे द्वियकारं द्विधकारं च द्वितीयं रूपम् इत्यर्थः। एवं किल, नाम धकारयकारयोः उभयोः अपि द्वित्वे, नाम धकारस्य अपि द्वित्वं क्रियते केन, अनचि च इत्यनेन। पुनः पूर्वधकारस्य दकारः तत्र भवति, सः दकारः धकारादेव लब्धः, एवं खलु। अतः उभयोः अपि द्वित्वे यकारस्य च द्वित्वं केन, यणोमयो द्वे वाच्ये। द्वियकारं द्विधकारं च द्वितीयं रूपम् इत्यर्थः। नाम द्वितीये रूपे तत्र कथं श्रवणं भविष्यति, सु द ध य यु उपास्य सुध्युपास्यः इति श्रवणं भविष्यति। समीचीनम्। तदनन्तरं कथयति तृतीयं रूपं किं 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 द्विधमेकयम् इति। मूले पश्यन्तु, द्विधम् एकयम् इति। नाम इदमेव उक्तं वा? सत्यं, द्विधम् एकयं नाम कथयति धकारस्य द्वित्वे यकारस्य द्वित्वाभावे, नाम धकारस्य तु द्वित्वं क्रियते परन्तु यकारस्य द्वित्वं न क्रियते। यतः विकल्पः खलु, वक्तुः विवक्षानुसारम् अस्ति, कुत्र सः द्वित्वं कुर्यात् कुत्र द्वित्वं न कुर्यात्। धकारस्य तु द्वित्वं कृतं परन्तु यकारस्य न कृतं, तर्हि तादृशे प्रयोगे द्विधं नाम द्वौ धकारौ लप्स्येते, पूर्वधकारस्य तु दकारः भविष्यति। द्विधम् एकयञ्च तृतीयं रूपं, यकारः एकः एव भविष्यति, सु द ध युपास्यः इति तृतीयं रूपम् इत्यर्थः। भवन्तः प्रक्रियां यदि लिखन्तः भवन्ति तर्हि स्पष्टता भवति, अन्यथा बुद्धौ अपि स्पष्टता भवितुमर्हति। यतः इतः पूर्वं सर्वेपि नियमाः अस्माभिः पठिताः ज्ञाताः इति कृत्वा। अग्रे कथयति एकदं द्वियं, तत्र मूले उक्तं किम्, एकदं द्वियं नाम एकधकारस्य द्वित्वाभावे, नाम धकारस्य द्वित्वाभावे यकारस्य द्वित्वे, नाम धकारस्य तु द्वित्वं न कुर्मः, तदा तु एकः एव धकारः लभ्यते, परन्तु यकारस्य द्वित्वं कुर्मः यथा विकल्पेन खलु। अतः एकदं द्वियं च रूपं चतुर्थं रूपम् इत्यर्थः। एवञ्च तदा सु ध य युपास्यः इति रूपं लप्स्यते इत्यर्थः। सुध्युपास्य इति तत्र मूले उक्तं किं पश्यन्तु, सु द ध्युपास्य, मूले यद्रूपम् उक्तं वर्तते तद्विधम् एकयं वर्तते। सर्वाणि न लिखितानि, कुतः, तद् गौरवत्वात्, नाम सर्वेषाम् अन्येषां त्रयाणां रूपाणां तत्र व्याख्यानम् एव कृतम्, एवं खलु। अतः एवं रीत्या तत्र सुध्युपास्यः इत्यस्य प्रयोगस्य सिद्धिः भवति। तर्हि पश्यन्तु, एकं प्रयोगमादाय, एकस्य प्रयोगस्य सिद्धिमादाय महती तत्र शास्त्रस्य व्यवस्था अस्माकं कृते सूत्रकारेण बोधिता। समीचीनम्। अस्तु, अत्र अग्रे केचन विचाराः सन्ति, ते विचाराः चिन्तनीयाः वर्तन्ते। किं कथयति इह न भूसुधियोः इति निषेधस्तु न भवति, तस्य अजादौ स्वपि विधानात् इति। न भूसुधियोः इति सूत्रं किं कथयति भू सुधि एते इत्येतयोः, नाम एतत् शब्दद्वयस्य यणादेशो न भवति, एवं खलु। कदा, अचिपरतः। भू अपि च सुधि अनयोः
यणादेशः न भवति यदा अच् परतः भवति इति। तर्हि अत्रापि सुधी इत्यस्मात् परतः अच् अस्ति एव खलु, उपास्य इत्यस्य अच् अस्ति एव खलु। तर्हि कथं यण् कृतः अत्र इको यणचि इत्यनेन? इको यणचि इत्यस्य निषेधः वर्तते। कः? न भूसुधीयोः। यतः क्वचित् यण् नापेक्षितः, क्व नापेक्षितः तानि ते प्रयोगाः तु सुधीयः इत्यादयः प्रयोगाः तु शब्दाधिकारे द्रक्ष्यन्ते अस्माभिः, परन्तु तस्य अत्र प्रवृत्तिः न भवति। कुतः? कथयति, तस्य अजादौ सुपि विधानात्। अजादिः सुप् यदा परतः भवति तदा एव तस्य विधानं क्रियते। अत्र तु उपास्यः इति सुप् नास्ति, अजादित्वम् अस्ति, परन्तु तस्य सुप्त्वं नास्ति, वा न वा? अतः अजादौ सुपि परतः एव सः निषेधः प्रवर्तते, न भूसुधीयोः। अतः सः निषेधः अत्र भवति इति तु न शङ्कनीयम् इत्यर्थः। समीचीनम्। अपरामपि स्पष्टतां कुर्वन्नस्ति। कथयति, इको सवर्णसूत्रं भवति, इको सवर्णे शाकल्यस्य ह्रस्वश्च इति। इत्यपि न, तेन सूत्रेण किमुच्यते? तेन सूत्रेण उच्यते पदान्ताः इकः ह्रस्वाः वा स्युः, असवर्णे अचि, नाम विकल्पेन ह्रस्वाः भवन्ति। ह्रस्वविधानेन तत्र पक्षे तर्हि यणपि न भवति। अतः एकं रूपं तत्र सुधि उपास्यः, यणरहितमपि एकं रूपं लभ्येत यदि इको सवर्णे शाकल्यस्य इति अस्माभिः पठिष्यमाणस्य सूत्रस्य अत्र प्रवृत्तिः स्यात्। तर्हि सुधि उपास्य इति प्रयोगस्तु अनिष्टः एव, अत्र सन्धिरेव अपेक्षितः। तर्हि तदपि सूत्रम् अत्र न प्रवर्तते। कुतः न प्रवर्तते? न समासे इति तत्र नियमः कश्चन पठिष्यते वार्तिकत्वेन। नाम इको सवर्णे शाकल्यस्य ह्रस्वश्च इति सूत्रं समासे न प्रवर्तते, समासे तस्य प्रवृत्तिर्न भवति। सुध्युपास्यः इति उदाहरणं समासविषयः, समासविषयम् इदम् उदाहरणं, समासः विषयः यस्य। अतः समासे इको सवर्णे शाकल्यस्य ह्रस्वश्च इत्यपि न प्रवर्तते। तच्च अनुपदमेव अग्रे स्फुटी भविष्यति यदा वयं न भूसुधियोः इको सवर्णस्य शाकल्यस्य ह्रस्वश्च इत्यादीनि सूत्राणि अग्रिमप्रकरणे पठिष्यामः तत्र। समीचीनम्। एवञ्च सुध्युपास्यः इति उदाहरणं तु सिद्धं, परन्तु इको यणचि इत्यस्य अन्यानि उदाहरणानि द्रष्टव्यानि वर्तन्ते। एतावता तु इकः स्थाने यणि अपि यकारः भवति इति एतावतः एव विचारस्य अस्माभिः तत्र स्पष्टीकरणं कृतं वर्तते। समीचीनम्। अग्रे अत्र कथ्यते मध्वरिरिति उदाहरणं दीयते। मध्वरिः नाम इक प्रत्याहारे द्वितीयः यः उवर्णः वर्तते तस्य यणादेशस्य उदाहरणमिदं। कथयति मधुर्नाम असुरविशेषः इति। मधुः कश्चन दैत्यः, कश्चन असुरः तस्य नाम, अथवा वसन्तर्तोः अपि नाम भवति मधुः इति। दैत्यस्यापि कस्मिंश्चित् कथानके नाम स्यात्। तस्य अरिः शत्रुः, तस्य अरिः नाम शत्रुः इत्यर्थः। अर्थं कथयति, तस्य अरिः अर्थात् शत्रुः। कः? मध्वरिः इति। हरिरित्यर्थः नाम हरिः यः सः मधोः शत्रुः। यद्यपि हरिः नाम ईश्वरः, सः राक्षसाणां शत्रुः न भवति। यतः ईश्वरतत्त्वं तु शत्रुभावं वैरभावं न स्थापयति, परन्तु राक्षसाः तं हरिं स्वकीयं शत्रुं मन्वते। अतः एषा अवधारणा लोके वर्तते, नाम हरिः तस्य शत्रुः इति। तर्हि किं कथयति? तस्य शत्रुः मध्वरिः, हरिरित्यर्थः। अस्तु, अग्रे किं कथयति? अत्र धकारात् उकारस्य स्थानतः आन्तर्यात् यथासङ्ख्यपरिभाषया वास् वकारः इति। नाम अत्र उकारस्य स्थाने तत्र वकार एव कुतः इत्युच्यमानं वर्तते।
इति वर्णस्य स्थाने वकारः एव कुतः इति चेत् तत्र कारणद्वयं पठितमेव अस्माभिः पूर्वं, नास्ति क्लेशः। स्थानतः अन्तर्यात् अर्थात् स्थानेन्तरतमः प्रसङ्गे सति सदृशतम आदेशः स्यात्। अतः अत्र सदृशतमः कः वर्तते इति चेत् उकारः एव। अतः अयम् उकारः अस्य स्थाने आगत्य उकारस्य सदृशतमः कः वर्तते इति चेत् वकारः एव। अतः अयं वकारः अस्य स्थाने आगत्य तिष्ठति। समीचीनम्। एवं किल। अतः तत्र किम् उच्यते चेत् एकं कारणम् इदमुच्यते, नाम उकारस्य वकारः स्थानेन्तरतमः इत्यनेन लब्धः भवति। समीचीनम्। कारणान्तरञ्च अत्र उच्यते। किं यथासङ्ख्यपरिभाषया वा इत्यपि कश्चन पक्षः अस्माभिः पूर्वं पठितः। पूर्वपक्षिणा तत्र खण्डनम् आरब्धमासीत्, पक्षद्वयं दत्तमासीत्, तस्य अपि निराकरणं कृतमासीत्। एवं खलु स्मरेयुः। सुधी उपास्य इत्यत्र ईकारस्य यकारादेशे कर्तव्ये। तर्हि तत्र उक्तं भोः यथासङ्ख्यपरिभाषया अपि अत्र भवितुम् अर्हति उकारस्य वकारः इत्यपि भाष्यसम्मतमेव वर्तते। अतः प्रकारद्वयेन अत्र उकारस्य वकारः भवितुम् अर्हति इत्यर्थः। समीचीनम्। अग्रे कथयति, न चात्र वकारस्य दन्तस्थानाधिक्यात् न स्थानसाम्यम् इति वाच्यम्। एवं खलु। नाम उकारस्य उच्चारणस्थानं तु ओष्ठौ तावदेव, वकारस्य तु दन्तौष्ठम् इत्युच्यते। नाम दन्ताः अपि तस्य उच्चारणस्थाने कारणीभूताः भवन्ति। अतः दन्तस्थानाधिक्यात् न स्थानसाम्यम् इति वाच्यं, नाम स्थानसाम्यम् अत्र नास्ति इति न वाच्यम्। एवं खलु। कुतः कथयति, यावत् स्थानसाम्यस्य सावर्ण्यप्रयोजकत्वेपि आन्तरतम्ये किञ्चित् स्थानसाम्यस्यापि प्रयोजकत्वात् इति अस्माभिः पूर्वं तत्रैव, नाम यत्र अनेकविधमान्तर्यं तत्र स्थानतान्तर्यं बलीयः इत्यत्र चेता स्तोता इत्यादीनि उदाहरणानि यदा साधितानि विचारितानि, एवं खलु, तत् परिभाषापठनवेलायां तत्र एषः सिद्धान्तः पठितः आसीत्, भवन्तः स्मरेयुः। नाम सावर्ण्याय यद्यपि यावत् स्थानसाम्यमेव अपेक्षितं सत्यं, यावत् स्थानसाम्यस्य सावर्ण्यप्रयोजकत्वेपि, नाम यावत् स्थानसाम्यम् अपेक्षितम् इति सिद्धान्ते सत्यपि आन्तरतम्ये यत्किञ्चित् स्थानसाम्यस्यापि प्रयोजकत्वं स्वीक्रियते। आन्तरतम्यं नाम सादृश्याधिक्यं यत्र अस्माभिः प्रतिपादनीयं भवति, अथवा यत्र तदेव सादृश्यार्थं यत्र अनेकविधमान्तर्यं भवति तत्र आन्तर्यस्य निर्णयाय यत्किञ्चित् स्थानसाम्यमपि प्राप्यते यदि तदपि प्रयोजकं भवति, तदपि गृह्यते। तत्र सप्रयोजनम् अस्माभिः चेतास्तोता इत्यत्र पठितमेव। तच्च स्मारयन्नपि अस्ति व्याख्याता अग्रे। किं कथयति, अन्यथा चेतास्तोता इत्यादौ इकारादेः एकाराज्जनापत्तेः इति। अन्यथा चि त्रिच् स्तु त्रिच् इत्यत्र इकारस्य एकारः कदापि न स्यादेव, अथवा उकारस्य ओकारः कदापि न स्यादेव। कुतः, इकारस्य तत्र तालुस्थानम्, एकारस्य तु एदैतोः कण्ठोष्ठम्, एदैतोः कण्ठतालु तत्र कण्ठाधिक्यमपि वर्तते। उकारस्य तु ओष्ठौ इति उच्चारणस्थानम्, ओकारस्य तु ओदौतोः कण्ठोष्ठं, तत्रापि ओष्ठाधिक्यं, तत्रापि कण्ठाधिक्यं वर्तते। अतः अनयोः स्थाने कदापि एकारः अथवा ओकारः न स्यादेव। कथयति एकाराद्यनापत्तेः, नाम तेषाम् अनापत्तिरेव स्यात्। न आपत्तिः अनापत्तिः, आपत्तिः नाम प्राप्तिरेव न स्यात्। अतः तत्र आन्तरतम्यसन्दर्भे तु अस्माभिः यत्किञ्चित् स्थानसाम्यमपि गृह्यते इति सप्रयोजनम् अस्माभिः पूर्वं प्रतिपादितं। तद्वद् अत्रापि नाम उकारस्य स्थाने वकारः न भवितुमर्हति, पूर्णतया स्थानसाम्यं नास्ति इति कृत्वा, वकारे स्थानाधिक्यम् अस्ति इति कृत्वा तत्र वकारः भवितुं नार्हति इति तु न शङ्कनीयं। यतः आन्तरतम्ये तत्र आन्तरतम्यस्य विधाने कर्तव्ये अस्माभिः यत्किञ्चित् स्थानसाम्यमपि स्वीक्रियते। अन्यत्र तु पूर्णतया एव स्थानसाम्यं, तत्र सावर्ण्याय स्थानसाम्यम् अस्माभिः ग्राह्यम् इत्यपि अस्माभिः पूर्वं
विचारितं चर्चितम् अस्तु। अग्रे उच्यते धात्रंश इति। मूले उक्तं खलु धात्र। मध्वरि इत्यत्रापि तद्वित्वादिकं भवद्भिः पठितमेव, भवन्तः तस्य आचरणम् अथवा विधानं कर्तुं शक्नुवन्ति। एवं किल म का स्थितिः जाता, म ध व अरि। तर्हि अनचि च इत्यनेन धकारस्य द्वित्वं भवति, तद्वत् झलान् जशन्ते इत्यादि सर्वं प्रवर्तते खलु। एवं खलु अत्रापि व इति इत्यस्य संयोगान्तलोपः प्राप्तः भवति, पूर्ववदेव सर्वोपि निषेधः अत्रापि मन्तव्यः। धकारस्य द्वित्वं भवति वा इति तु चिन्तनीयं। केन? यणोमयो द्वे वाच्ये। मयः परस्य मयि धकारः अस्ति, तर्हि वकारः यणि अन्तर्भवति वा इत्येतत् सत्यं भवति खलु। अतः वकारस्यापि द्वित्वं भवति खलु विकल्पेन। अतः अत्रापि रूपचतुष्टयं लभ्येत वा इति चिन्तयन्तु भवन्तः। भवतां कृते गृहकार्यम् अस्ति। श्रोतृभ्यः भवद्भ्यः ये नियमेन शृण्वन्तः सन्ति, यदि उभयोः अपि विधानयोः अत्र प्रवृत्तिः वर्तते, कयोः? अनचि च इत्यस्य अथवा यणोमयो द्वे वाच्ये इत्यस्य, तर्हि अत्रापि विकल्पेन रूपचतुष्टयं प्राप्तुं शक्नुयाम। यदि प्रवृत्तिर्नास्ति तर्हि न तावदेव। अस्तु, वयं तु अग्रे गच्छन्तः स्मः। अग्रे प्रयोगः कः? तदेव धात्रंशः इति। कथं विग्रहः अत्र? धातुः अंशः, धाता कः? ईश्वरः, विधाता। धारयति सर्वमपि जगत्, जडजङ्गमरूपं दृश्यमानम् अदृश्यमानं सर्वविधमपि यः धारयते सः धाता। लुधाय धारणपोषणयोः इति धातोः तत्र त्रिचि प्रत्यये सति धाता इति लभ्यते। अतः धातुः अंशः धात्रंशः इत्युच्यते। एवं किल। अतस्तत्र स्थितिः का? धातृ अंशः इति। एवं खलु। ऋ वर्णस्य स्थाने कः आगच्छति? रेफः। एवं किल। आन्तर्याद्वा यथासङ्ख्यपरिभाषया वा। अतः धातृ अंश मेलनेन धात्रंश सुसस्यऋत्वविसर्गे सति धात्रंशः इति प्रयोगः भवति सिद्धः। समीचीनम्। तत्र कथयति अग्रे। किं कथयति? तत्र तकारस्य एव द्वित्वं, न तु रेफस्य इति अनुपदमेव वक्ष्यते। अत्र तकारस्य द्वित्वं भवति। धात् ऋवर्णस्य स्थाने कः आगतः? रेफः आगतः। अतः केन द्वित्वम्? अनचि च इत्यनेन। कुतः? अचः परस्य, धा इत्यत्र धकारोत्तरवर्ती यः आकारः, तस्मात् परस्य यरः, त इति वर्णः यर् प्रत्याहारे अन्तर्भवति खलु, तस्य द्वित्वं भवति, न तु अचि। परतः अच् नास्ति, रेफः लब्धः वर्तते। अतः तकारस्य एव द्वित्वं भवति, परन्तु रेफस्य तु न भवति। अतः अत्र चत्वारि रूपाणि नैव लप्स्यन्ते। यथा मध्वरिः सुद्युपास्य इत्यत्र चत्वारि रूपाणि लभ्यन्ते, तद्वद् अत्र न। अतः अत्र कुतः रेफस्य द्वित्वं न भवति? कथयति? न तु रेफस्य इति अनुपदमेव वक्ष्यते। क्व? अचोरहाभ्यां द्वे इत्यत्र। तत्र किमुच्यते? अचः पराभ्यां रेफहकाराभ्यां परस्य यरः द्वे वा स्तः इति तत्र उच्यते। नाम अचः पराभ्यां रेफहकाराभ्यां परस्य यरः द्वित्वं भवति इति। एवं किल। अतः कस्य द्वित्वं न भवति? कस्य विषये उच्यते? नाम धात्रंशः इत्यत्र यः रेफः वर्तते, यः यणसन्धिं विधाय लब्धः वर्तते, तस्य रेफस्य द्वित्वं न भवति इति। एवं खलु। केन द्वित्वं प्राप्तं वर्तते वा? केन? यणोमयो द्वे वाच्ये इत्यनेन। तत्र मयः इति पञ्चमी। मयः परः अयं रेफः अस्ति वा? पश्यन्तु। धातृ
इति। त इति वर्णः मयि प्रत्याहारे आयाति वा इति चेत् आगच्छति। ततः परः एषः र यण् प्रत्याहारे अन्तर्भवति वा सत्यं भवति। तथापि तस्य द्वित्वं यणोमयो द्वे वाच्ये इत्यनेन न भवति इति कथयन् अस्ति। कुतः कथयति? तद् अग्रे वक्ष्यते, नाम अनुपदमेव वक्ष्यते। क्व अचोरहाभ्यां द्वे इत्यत्र वक्ष्यते। अतः भवन्तः अधुनैव अचोराहाभ्यां द्वे इत्यत्र गत्वा अस्याः पङ्क्तेः उल्लेखं कर्तुं शक्नुवन्ति। नाम अचोरहाभ्यां द्वे इत्यत्र इति तत्रत्यं व्याख्यानं पठित्वा धात्रंश इत्यत्र रेफस्य द्वित्वं कुतः न भवति इति तत्र वक्ष्यते। वयमपि तत्र तत् पठित्वा अस्य समन्वयनं तत्रैव करिष्यामः। अथवा मम यदि तत्र विस्मृतं स्यात् तर्हि अपि भवन्तः एतत् पौर्वापर्यसम्बन्धं मनसि संस्थाप्य अस्याः पङ्क्तेः समन्वयनं कर्तुं शक्ष्यन्ति। किमर्थं च अत्र द्वित्वं न भवति इति स्पष्टता भविष्यति। सद्यः अत्र यदि तं विचारम् आरभे तर्हि अचोरहाभ्यां द्वे इति सूत्रमादौ व्याख्यातव्यं भविष्यति। तावच्च अत्र न क्रियते। अतः वयम् एतावदेव अत्र नाम रेफस्य द्वित्वं न भवति इति अचोरहाभ्यां द्वे इत्यत्र वक्ष्यते एतावदेव श्रुत्वा सद्यः अग्रिमं विचारं प्रविशन्तः स्मः। एवञ्च इतः अग्रिमं विचारं लाकृतिः इत्यत्र विचारः अस्ति कश्चन, तं विचारं वयम् अग्रिमे पाठे श्रोष्यामः अथवा पठिष्यामः। तच्च अग्रे एव स्फुटीभविष्यति। एवञ्च अद्यतनपाठस्य अत्रैव मङ्गलं भवति। तत्र समापनञ्च भवति। मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अत्सन्धिप्रकरणस्य 17 अयं पाठः सम्पन्नतां गतः।